ॐ मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वजा मङ्गलं पुण्डरीकाक्ष मङ्गलायतनो हरि। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ॐ यपवित्रः पवित्रो वा सर्वावस्थाङ्गतो वा यः स्मरेत् पुण्डरीकाक्षं सवायाभ्यन्तरः शुचिः। ॐ पुण्डरीकाक्ष पुनादो पुण्डरीकाक्ष पुनादो पुनादो पुण्डरीकाक्षः। आचम्य ॐ केशवाय नमः। ॐ नारायणाय नमः। ॐ माधवाय नमः। हस्तौ प्रक्षालनं गोविन्दाय नमो नमः। ॐ स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। हस्ते अक्षरपुष्पाणि गृहीत्वा ॐ द्यौः शान्तिरन्तरिक्षगुं शान्ति पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः फलपदयः शान्तिर्विश्वे देवाः शान्तिब्रह्म शान्तिः सर्वगुं शान्ति शान्तिरेव शान्तिः क्षमा शान्तिरेधि यतो यदः समीहते ततो नो अभयं शं नः कुर्प्रजाभ्यो भयं नः पशुभ्यः। महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां सतीपुरन्दराभ्यां नमः। मातापितृगणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गा भवानी मणिकर्णिकां वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भाणो ब्रह्म विष्णु महेश्वरान् सरस्वती पणं व्यादो सर्वकामार्थसिद्धये सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। सङ्कल्पः हस्तिजलाक्षरपुष्पाणि गृहीत्वा सङ्कल्पं स्मरेयुः त्रिवारं वदेयुः। ॐ विष्णवे नमः। ॐ विष्णवे नमः। ॐ विष्णवे नमः। ॐ विष्णुरविष्णुरविष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञाः अद्य श्री ब्राह्मणोनि द्वितीये प्रारभे श्री श्वेतवाराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतमे युगे कलियुगे कलिप्रथम चरणे जम्बूद्वीपे भरतखण्डे भारतवर्षे आर्याव्रतेकदेशान्तर्गत अविमुक्तवाराणसी क्षेत्रे आनन्दवने महाश्मशाने गौरीमुखे त्रिकण्टकविराजिते भागीरथ्याः पश्चिम दिग्भागे विक्रमशके बोद्धावतारे तिलकनामाब्दसंवत्सरे श्रीसूर्ये दक्षिणायने मासानां मासोत्तमे मासे शुभे मानसि समासे शुक्ले पक्षे शुक्लपक्षीया अद्य प्रतिपदायां महापर्वण पुण्यतिथौ अद्य वासरोणवासराणविदायां शुभनक्षत्रे शुभयोगे शुभकर्णे सुचन्द्रे शेषे सुग्रहेषु यथा यथा राशि स्थाने स्थितस्तु एवं ग्रह गुणगण विशेषण विशिष्टायां वेलायां शुभ पुण्यतिथौ गोत्रनामः। आत्मनः श्रुति स्मृति पुराणोक्त वेदोक्त शास्त्रोक्त फल प्राप्त्यर्थम कायिक वाचिक मानसिक सांसारिक सांसार्गिक ज्ञाता यज्ञात सर्वदोष पाप शमनार्थम समस्त जनानां कल्याणार्थं विश्व कल्याणार्थं सर्वत्र यश विजय कृति लाभादि प्राप्त्यर्थं च अद्य दिने नव ब्राह्मण द्वारा माते श्री गंगा देवी पूजनम् अहं करिष्ये। गणपति स्मरणम्। ॐ मा गणानां त्वा गणपतिगुं हवामहे प्रियाणां प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे। दशो मम आहमदानि गर्भधमा त्वं। कामदासि गर्भदम् अम्बे अम्बिकेऽम्बालिके नमानयति सद्यस्वकः सुभद्रिकां कम्पिलवा नमः। अदपयस्तानमाम् ॐ पायः पृथिव्यां पाय ओभधे भूपायो दिव्यान्तरिक् पायोधाः पायस्वदेः प्रदिशः सन्तु मह्यम्। पयस्तानं समर्पयामि मातेश्वरीगणकमलेभ्यो नमः। पयस्तानान्ते शुद्ध्योदकस्तानम् ॐ शुद्धवालः सर्वशुद्धवालो मणिवालस्त आश्विना चेतः चेताक्षोरुणस्ते रुद्राय पशुपदय कर्णाजामा अवलिप्ता रुद्राणमो रूपाः पार्जन्याः। शुद्ध्योदकस्तानीयं जलं समर्पयामि मातेश्वरीगणकमलेभ्यो नमः। गन्ध अक्षरपुष्पमा ॐ त्वां गन्धर्वा अघोरस्त्वामिन्द्रस्त्वां बृहस्पति त्वामोभधे सोमोरात् बिल्वाणक्ष्मादमुच्यका अक्षण्डामि मादन्तस्वप्रि अधोघता अस्तोघत स्वभाण बिभ्राणविष्ठयामतीजोजान्विन्द्रदेह ओखधेः प्रतिमोदधवां पुष्पवदे प्रजोवरेः अथवा इव सजित्वारेर्भिरुध पारैष्टवः। गन्धाक्षरपुष्पाणि समर्पयामि। दुर्वाङ्कुरान् काण्डात् काण्डात् प्ररोहं दें पारुघ पारुघस्परे एवानो दुर्भे प्रगणुद रसतेन च नमो फिल्मिने च कवचिने च नमो फल्मिने च परोति च नमः श्रुताय च श्रुतसेनाय च द्वन्द्व्याय च हणन्याय इदं विस्तुर्विजग्रमेत्रे धानिदधे पदं वा समूढमद्यव सुरे स्वाहा। ध्रुवाङ्कुराणि बिल्वपत्राणि तुलसी हेमरूपं समर्पयामि। नानापर्वद्रव्याणि अहिरिव भोगैः व्रजेति पाहुञ्जाय हेतुं परिवाधमानः हस्तगणाप्यस्वापयुणानि पुमान् पुमाग्गुसं परिपादुप्यस्वत् सिन्धोरिव प्राध्वने सुधना सपादप्रमिय पदवाहा त्रिरस्य धारा अनुकोणपादिका भिन्दन्नर्मिभिः पिण्वमान् सिन्दुराभूषणं समर्पयामि। नैवेद्यं नाभ्या आसीदन्तरिक्षगुं शेष्णोहृदयं समवर्तनापभ्यां भोवर्जितः श्रोत्रार्थ लोकां अकल्पयन्। नैवेद्यं निवेदयामि। नैवेद्यां देवं प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्याणाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा। मध्ये मध्ये पानीयं मुद्रापूर्णं जलं समर्पयामि। हस्तौ प्रक्षालनम आरारधिक्यमाम् ज्वालामालिन्यै नमः रत्नेश्वर्यै नमः। सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि। ॐ ईदग्गुं हविः प्रजननं मे अस्तु दशवीर सर्वगणग्गो स्वस्तये आत्मधनि प्रजाधनि पदधनि लोकधन्यभय अग्निः प्रजां बहुलं मे करोत्वन्नं पयोरे अधमासु धत्ता कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रः सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं कदलीकर्मसम्भूतं कर्पूरं सुप्रदीपितम् आरार्तिक्यमहं कुरमे पश्य मे वरदो भव। कर्पूरनीराञ्जनं समर्पयामि। जलेनाशीतलीकरणं पुष्पै देवताधिवन्दनम आरोग्यार्थे आत्माधिवन्दनं परमात्माधिवन्दनम् आरार्तिग्रहणम हस्तौ प्रक्षालनम् मन्त्रपुष्पाञ्जलिः। ॐ यज्ञेन यज्ञमयजन्त देवास्ताणि हर्माणि प्रथमान्यास देहणाकं महिमानः सजन्त यद्रवुर् साध्याः सन्ति देवा। नानासुगन्धिपुष्पाणि यथा कालोद्भवानि पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वरे। मन्त्रपुष्पाञ्जलिं समर्पयामि। मातेश्वरीगणकमलेभ्यो नमः। तीर्थाणि प्रचरन्ति श्रीकाहस्तानि खङ्गिण तीर्थाकुसहस्रयोजनेव धनवानि तन्मस् नमः सर्वहितार्थाय जगदाधारहेतवे साष्टाङ्गोऽयं प्रणम्य सुप्रयत्नेन मया कृता। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभाव रक्ष रक्ष परमेश्वरी नमः पार्वती पदे हर हर महादेव।